अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। उपराष्ट्रपतेः निर्वाचनार्थं मतदानम् अद्यास्ति संकल्पितम्। राष्ट्रीय जनतांत्रिक संयुत्याः प्रत्याशिनः सीपी राधाकृष्णन् इत्यस्य अथ इंडी संयुत्याः प्रत्याशिनः बी सुदर्शन रेड्डी इत्यस्य च मिथः द्वन्द्वस्थितिः। अद्य भवेत् मतगणना। प्रधानमंत्री नरेंद्र मोदी पंजाब हिमाचल प्रदेशयोः प्रवासं कुर्यात्। जलप्लवग्रस्तानां क्षेत्राणां वायवीयं निरीक्षणं कृत्वा पीडितान् अपि सम्मिलेत् असौ। मॉरिशस देशस्य प्रधानमंत्री नवीन चंद्र रामगुलामः अद्य प्रभृति भारतयात्रायाम्। 8 दिवसीय प्रवासावधौ राष्ट्रपतिपदासीनां द्रौपदी मुर्मु वर्याम् अथ प्रधानमन्त्रिणं मोदिनं सम्मिलेत् असौ। नेपालदेशे हिंसायाः विरोधप्रदर्शनस्य च अनन्तरं प्रशासनेन जनसञ्चारमाध्यमेभ्यः प्रवर्तितः प्रतिबन्धः अपसारितः। 19 जनानां तत्र अभवत् मृत्युः। एशिया कप क्रिकेट टूर्नामेंट इत्येषा हि प्रतियोगिता अद्य प्रभृति संयुक्तारबामीरात देशे भवेत् समारब्धा। अफगानिस्तान हांगकांग इत्यनयोः मिथः भवेत् प्रथमा स्पर्धा। अथ वार्ताः विस्तृतीकृताः। उपराष्ट्रपति निर्वाचनक्रमे अद्य मतदानं संकल्पितमस्ति। एतस्मिन् निर्वाचने राष्ट्रीय जनतांत्रिक संयुत्याः अथ महाराष्ट्र राज्यस्य राज्यपालः सीपी राधाकृष्णन् इत्येतस्य स्पर्धा इंडी संयुत्याः प्रत्याशिना अथ सर्वोच्चन्यायालयस्य पूर्वन्यायाधीशस्य बी सुदर्शन रेड्डी इत्यनेन समम् अस्ति। संसदि उपराष्ट्रपति निर्वाचनार्थं मतदानं प्रातः 10 वादनात् आरभ्य सायं 5 वादनं यावत् समायोजितं स्यात्। मतगणना तावत् सायं 6 वादने अनुष्ठिता भवेत्। तदनु परिणामः अपि घोषितः भवेत्। तावत् संसदि सांसदानां गणनानुगुणं राष्ट्रीय जनतांत्रिक संयुति दलस्य प्रत्याशिनः सीपी राधाकृष्णन् इत्येतस्य विजयस्य संभावना अपेक्षया अधिका अस्ति इति। प्रधानमंत्री नरेंद्र मोदी गतदिने आयोजिते राष्ट्रीय जनतांत्रिक संयुति दलस्य सांसदानाम् उपवेशने सहभागितां समाचरितवान्। प्रधानमंत्री स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र उपवेशनस्य सूचनां प्रकाशयन् लिखितवान् यत् दिल्ल्याम् आयोजिते राष्ट्रीय जनतांत्रिक संयुति दलस्य उपवेशने भागं गृहीतवान्। उपवेशने राष्ट्रीय जनतांत्रिक संयुति दलस्य सांसदाः सम्मिलिताः आसन्। सहयोगी दलानां सांसदाः उपराष्ट्रपतिपदाय थिरु सीपी राधाकृष्णन् इत्येतस्य प्रत्याशित्वम् अभिलक्ष्य उत्साहं प्रकटितवन्तः। प्रधानमंत्री कथितवान् यत् जनानाम् अनुसारं राधाकृष्णन् इत्येषः एकः उत्कृष्टः उपराष्ट्रपतिः भविष्यति अथ स्वीयज्ञानेन अनुभवेन च उपराष्ट्रपतिपदं समृद्धं करिष्यति इति। तत्रैव केन्द्रीय मंत्री किरेन रिजिजू इत्येषः अद्य आयोज्यमानाय उपराष्ट्रपतिनिर्वाचनाय राष्ट्रीय जनतांत्रिक संयुति दलस्य सीपी राधाकृष्णन् इत्येतस्य प्रत्याशिपक्षे जयस्य आशां प्रकटितवान्। असौ कथितवान् यत् देशहितम् अभिलक्ष्य अन्यदलानामपि अनेके सांसदाः सीपी राधाकृष्णन् इत्येतस्य समर्थनं करिष्यन्ति इति। मुझे लगता है कि सीक्रेट वोटिंग है और एनडीए के ओर से आदरणीय सीपी राधाकृष्णन जी को जितना एनडीए पार्टी का वोट है उससे कई ज्यादा समर्थन मिलेगा, क्योंकि राष्ट्र हित में कई एमपी राधाकृष्णन जी को वोट देने के लिए सोच रहे हैं और ये देश हित में है कि एक बहुत अच्छा इंसान, राष्ट्रवादी विचारधारा वाला इंसान हमारा देश का उपराष्ट्रपति बने। प्रधानमंत्री नरेंद्र मोदी जलौघेन दुष्प्रभावितस्य हिमाचल प्रदेशस्य प्रवासम् अद्य कुर्यात्। एतस्मिन् क्रमे प्रधानमंत्री मोदी हिमाचल प्रदेशे जलौघेन भूस्खलनेन च दुष्प्रभावितानां क्षेत्राणां वायवीयं सर्वेक्षणं कुर्यात्।
तत्रैव प्रधानमन्त्री मध्याह्ने कांगड़ा इत्यत्र अधिकारिणः सम्मिलेत् अथ राज्यस्य स्थितिमालक्ष्य उच्चस्तरीयस्य समीक्षोपवेशनस्य अध्यक्षतामपि कुर्यात्। तत्रैव प्रधानमन्त्री कांगड़ा इत्यत्र जलौघपीडितान् अथ साहाय्योद्धारकार्ये संलग्नानि आपन्मोचनदलानि अपि सम्मिलेत्। ततः परं प्रधानमन्त्री नरेन्द्र मोदी पंजाब राज्यस्य जलौघ प्रभावितानां क्षेत्राणामपि वायवीयं निरीक्षणं कुर्यात्। सायं च प्रधानमन्त्री मोदी गुरदासपुरं प्राप्नुयात्। तत्र असौ वरिष्ठैः अधिकारिभिः समं चर्चां कुर्यात् अथ पंजाब राज्ये स्थितिमालक्ष्य समीक्षोपवेशनस्य अध्यक्षतामपि कुर्यात्। प्रधानमन्त्री गुरदासपुरे अपि जलौघपीडितान् अथ साहाय्योद्धारकार्ये संलग्नैः बलैः सममेव आपन्मोचनदलमपि सम्मिलेत्। अवधेयं यत् प्रधानमन्त्रिणः एतस्य प्रवासस्य उद्देश्यं कठिने समये राज्यद्वयस्य जनानां सहायतार्थं विधीयमानानां प्रयासानां निरीक्षणमस्ति इति। मॉरिशस देशस्य प्रधानमन्त्री डॉक्टर नवीन चंद्र रामगुलामः अद्य प्रभृति 8 दिवसीयां राजकीयां यात्राम् अभिलक्ष्य भारतं समागच्छति। वर्तमान कार्यकाले तदीया एषा भारतस्य प्रथमा राजकीय यात्रा अस्ति। स्वीय यात्रावधौ असौ राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्याम् अथ प्रधानमन्त्रिणं नरेन्द्र मोदिनं च मेलिष्यति। मेलनावधौ मॉरिशस देशस्य प्रधानमन्त्रिणः डॉक्टर रामगुलामस्य अथ प्रधानमन्त्रिणः नरेन्द्र मोदिनः मध्ये रणनीतिकसहभागिताम् इतोपि सुदृढां कर्तुं चर्चा भविष्यति इति सम्भाव्यते। एतेन सहैव मॉरिशस देशस्य प्रधानमन्त्री डॉक्टर नवीन चंद्र रामगुलामः मुम्बई, वाराणसी, अयोध्या, तिरुपति इत्येतादृशेषु स्थलेषु अपि गमिष्यति। इस्राएल देशस्य वित्तमन्त्री भारतयात्रायां समागतः अस्ति। अत्रान्तरे गतदिने दिल्ल्यां भारतप्रशासनेन अथ इस्राएल प्रशासनेन एकस्मिन् महत्त्वपूर्णे द्विपक्षीय निवेशपरे सहमतिपत्रे BIA इत्यत्र हस्ताक्षरं कृतम्। एतत् सहमतिपत्रं भारतस्य वित्तमन्त्रिपदासीनायाः निर्मला सीतारमणवर्यायाः अथ इस्राएल देशस्य वित्तमन्त्रिपदासीनस्य बेज़लेल स्मोट्रिच इत्येतस्य उपस्थितौ हस्ताक्षरितं गतम्। अवधेयं यत् भारत इस्राएल मुक्त व्यापार संधिम् अभिलक्ष्य एषा सहमतिः बृहत्तमपदक्रमत्वेन अनुमीयते। विदेशमन्त्री डॉक्टर एस जयशंकरः ब्रिक्स समूहवर्तिदेशानां नेतृसमुपवेशनं दृश्यश्रव्यमाध्यमेन सम्बोधितवान्। असौ तत्र सबलं प्रतिपादितवान् यत् ब्रिक्स देशाः वैश्विकार्थव्यवस्थायाः स्थिरतायै प्रवर्तमानसङ्घर्षाणां प्रभावं न्यूनं कर्तुम् अथ बहुपक्षवादे परिष्कारार्थं सम्भूय कार्याणि समाचरेयुः इति। असौ तत्रैव उक्तवान् यत् विश्वे प्रवर्तमान संघर्षस्य त्वरित समाधानानि अपेक्षितानि सन्ति। संघर्षगत प्रभावान् अपि असौ तत्र उद्धृतवान्। The world today also seeks an urgent resolution of ongoing conflicts. The global south has experienced a deterioration in its food, energy and fertilizer security. Where shipping is targeted, not just trade but livelihoods also suffer. A selective protection cannot be a global answer. An early end to the hostilities and undertaking diplomacy to ensure a durable solution is the obvious pathway before us. प्रधानमन्त्रिणः नरेन्द्र मोदिनः जन्मदिवसतः महात्मा गान्धी लाल बहादुर शास्त्री वर्ययोः जयन्तीं यावत् सेवापक्षः देशे आचरिष्यति। एतस्मिन् प्रसंगे उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः सेवापक्षार्थं क्रियमाणाः सज्जताः समीक्षितवान्। सेवापक्षे स्वच्छता, वृक्षारोपण, रक्तदान, स्वास्थ्य शिविर, चित्रकला प्रतियोगिता इत्येतादृशाः कार्यक्रमाः आयोजयिष्यन्ते। एतस्मिन् अवधौ विशिष्टजनानां सम्माननम् अपि भविष्यति अथ दिव्यांगजनेभ्यः साहाय्योपकरणानि अपि प्रदास्यन्ते। प्रधानमन्त्रिणः जन्मदिने नमो वन अथ नमो पार्क इत्येतयोः स्थापना अपि भवेत्। उत्तर प्रदेश मुख्यमंत्रिणा उपवेशने जनप्रतिनिधयः अथ पदाधिकारिणः च सक्रियरूपेण सहभागितायै निर्दिष्टाः सन्ति। तावत् अवधानयोग्यं यत् प्रधानमन्त्रिणः मोदिनः जन्मदिनतः सेवापक्षस्य शुभारम्भः भविष्यति। सेप्टेम्बर मासस्य 25 दिनाङ्के च पंडित दीनदयाल जयन्ती अपि आचरिष्यते। मुख्यमंत्री एतेषां
विविधा योजनानां सफलतायै सर्वसम्बद्धविभागेभ्यः निर्देशान् प्रकाशितवान्। सहैव सर्वकार्यक्रमाणां सूचनावृत्तादिकं नमो ऐप् अथ सरल पोर्टल इत्यनयोः पटलयोः अपि उपलब्धं कारयितुं योगी आदित्यनाथः अधिकारिणः निर्दिष्टवान्। शिक्षा मंत्रालयस्य विद्यालयीय शिक्षा विभागेन साक्षरता विभागेन च नवदिल्ल्याम् अन्ताराष्ट्रिय साक्षरता दिवसावसरे कार्यक्रमविशेषस्य आयोजनं कृतम्। केन्द्रीय शिक्षा राज्यमन्त्रिणं जयंत चौधरी इत्येतं समेत्य त्रिपुरा मिजोरम राज्ययोः शिक्षामन्त्रिणौ अपि कार्यक्रमे सम्मिलिताः अभवन्। ऐषमः अन्ताराष्ट्रिय साक्षरता दिवसार्थं विषयः अस्ति आङ्किकीय युगे साक्षरता संवर्धनम् इति। शिक्षा राज्यमंत्री जयंत चौधरी इत्यसौ संबोधितवान्। असौ तत्र उक्तवान् यत् देशे समग्रतया साक्षरता लक्ष्यम् अवाप्तुम् उल्लास इत्यस्य नवभारतपरस्य साक्षरता कार्यक्रमस्य समारम्भः कृतः अस्ति, यत्र आङ्किकीय साक्षरतायै प्रामुख्यं कल्पितमस्ति। डिजिटल लिटरेसी इज अ मेन पिलर ऑफ आवर डेफिनेशन, जो हमने परिभाषा उल्लास अपने साक्षरता की दी है। संपूर्ण साक्षरता का जो एक अभियान चलाया गया है, जिसका आज हम जश्न मना रहे हैं, उसकी परिभाषा में है डिजिटल लिटरेसी। भारत ने दुनिया के लिए, खास तौर से ग्लोबल साउथ के लिए एक सुनहरा उदाहरण पेश किया। और जब G20 यहाँ भारत में हुआ तो एक टास्क फोर्स ने इस पे अध्ययन किया और अपने रिपोर्ट में उन्होंने इस बात को माना कि भारत ने DPI के माध्यम से जो डिजिटल एसेट्स हमने क्रिएट किए हैं, पब्लिक इंफ्रास्ट्रक्चर तैयार किया है, जो सुधार सामाजिक सेवाओं के स्तर में 50 साल में भी शायद संभव नहीं होते, 10 साल में DPI के माध्यम से भारत ने करके दिखाया। नेपालदेशे हिंसापरस्य विरोधप्रदर्शनस्य अनन्तरं प्रशासनेन सामाजिके सञ्जालपटलेषु प्रवर्तितः प्रतिरोधः अपाकृतः। नेपालदेशे आचरितस्य प्रचण्डविरोधप्रदर्शनस्य अनन्तरं प्रधानमन्त्री केपी शर्मा ओली इत्येषः सामाजिके सञ्जालपटलेषु प्रवर्तितस्य प्रतिबन्धस्य अपाकरणपरां घोषणां कृतवान्। अवधेयं यत् उक्तसन्दर्भे समाचरिते विरोधप्रदर्शनावधौ प्रायः 90,000 मृताः जाताः, तत्रैव 300,000 व्रणिताः सूच्यन्ते। तत्रैव नेपालदेशस्य गृहमन्त्री रमेश लेखकः देशे जायमाने हिंसकप्रदर्शनमध्ये स्वपदात्यागपत्रं लिखितवान्। सप्तदशैशिया कप क्रिकेट टूर्नामेंट इत्येषा हि प्रतियोगिता अद्य प्रभृति संयुक्तारबामीरातदेशे समारब्धा भवेत्, यत्र अबुधाबी इत्येतस्य शेख जायद इत्यत्र क्रीडाङ्गणे आयोजिष्यमाणायां ग्रुप बी इत्येतस्यां समूह प्रथमस्पर्धायाम् अफगानिस्तान हांगकांग इति दलयोः मध्ये क्रीडा समाचरिता स्यात्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।